श्री महागणपति मंत्र विग्रह कवचम। ओम अस्य श्री महागणपति मंत्र विग्रह कवचस्य श्री शिव ऋषिः देवी गायत्री छंदः श्री महागणपतिर्देवता। ओम ह्रीं श्रीं क्लीं ग्लौं गं बीजानि गणपतये वरवरदेति शक्तिः सर्वजनं मे वशमानय स्वाहा कीलकं श्री महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः ग्लौं गं गणपतये तर्जनीभ्यां नमः वरवरद मध्यमाभ्यां नमः सर्वजनं मे अनामिकाभ्यां नमः वशमानय कनिष्ठिकाभ्यां नमः स्वाहाकरदलकरपृष्ठाभ्यां नमः। ओम श्रीं ह्रीं क्लीं हृदयाय नमः ग्लौं गं गणपतये शिरसे स्वाहा वरवरदशिखायै वषट् सर्वजनं मे कवचाय हुं वशमानय नेत्रत्रयाय वौषट् स्वाहा अस्त्राय फट्। ध्यानो बीजापूरगदेक्षुकार्मुकर्जा चक्राब्जपाशोत्पल व्रीह्यग्रस्व विशानरत्नकलशप्रोद्यत्कराम्बोरुहः ध्येयो वल्लभया सपद्मकरया स्लिष्टोज्ज्वलद्भूषया विश्वोत्पत्ति विपत्ति संस्थितिकरो विघ्नेश इष्टार्थदः। ओंकारो मे चिरः पातु श्रींकारः पातु पालकं ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं ब्रूयुगं मम ग्लौं बीजं नेत्रयो पातु गं बीजं पातु नासिकाम् गं बीजं मुखपद्मे व्यात् पद्मासिद्धिफलप्रदो नकारदन्तयो पातु पकारो लम्बिकं मम तकारः पातु मे ताल्वोर्यकार ओट्टयोर्मम वकारकण्ठदेशे व्यात् रकारश्चोपकण्ठके द्वितीयस्तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभो पार्श्वौ सदा मम दकार उदरे पातु सकारो नाभिमण्डले वकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्गे मेकारो जानुनोर्द्वयोग वकारः पातु मे गुल्पौ शकारः पादयोर्द्वयोग माकारस्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपोऽख्या वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपप्रभुः पूर्वे मां पातु श्रीरुद्रः श्रीं ह्रीं क्लीं फट्कलाधरः आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोहनः दक्षिणे श्रियमः पातु क्रीं ह्रं ऐं क्रीं प्रसौं नमः नैऋत्ये निर्ऋतिः पातु आं क्रीं क्रों क्रों नमो नमः पश्चिमे वरुणः पातु श्रीं क्रीं क्लीं फट् यसो नमः वायुर्मे पातु वायव्ये हूं ह्रीं श्रीं स्प्रें नमो नमः उत्तरे धनदः पातु श्रीं क्रीं श्रीं क्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जूं सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लौं क्लीं स्रौं नमो नमः अनन्ताय नमः स्वाहा अधस्ताद्दिशि रक्षतु पूर्वे मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मां दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा
उत्तरे वटुकः पातु ह्रीं वं वं वटुकः शिवः स्वाहा सर्वार्थसिद्धेश्च तायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमानसितभैरवः आग्नेयां पातु नो ह्रीं ह्रूं ह्रूं क्रों क्रों रुरुभैरवः दक्षिणे पातु मां क्लौं ह्रौं ह्रैं ह्रैं मे चण्डभैरवः नैऋत्ये पातु मां ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं श्रीं नमो नमः स्वागामे सर्वभूतात्मा पातु मां क्रोधभैरवः पश्चिमे ईश्वरः पातु क्लीं क्लीं उन्मत्तभैरवः वायव्ये पातु मां क्लीं क्लीं कपाली कमलेक्षणः उत्तरे पातु मां देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवः क्लीं क्लीं संहारभैरवः ऊर्ध्वं मे पातु देवेशः श्रीसम्मोहनभैरवः अधस्ताद्वटुकः पातु सर्वतः कालभैरवः इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदि चेत् आत्मनः सुखं जननी दारवद्गोप्या विद्यैषेत्यागमा जगुः अष्टम्यां च चतुर्दश्यां सङ्क्रान्तौ ग्रगणेष्वपि भौमे वश्यं पठेद्धीरो मोहयत्यखिलं जगत् एकावृत्त्या भवेत् विद्या द्विरावृत्त्या धनं लभेत् त्रिरावृत्त्या राजवश्यं तुर्यावृत्त्याखिला प्रजाः पञ्चावृत्त्या ग्रामवश्यं षडावृत्त्या च मन्त्रिणः सप्तावृत्त्या सभावस्या अष्टावृत्त्या भुवश्रियो नवावृत्त्या च नारीणां सर्वाकर्षणकारकौ दशावृत्तिः पठेन्नित्यं षण्मन्मासाभ्यासयोगतः देवतावशमायाति किं पुनर्मानवा भुवि कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवतादर्शनं सद्यो नात्र कार्या विचारणा अर्धरात्रे समुत्थाय चतुर्थ्यां भृगुवासरे रक्तमालाम्बरधरो रक्तगन्धानुलेपनः सावधानेन मनसा पठेत् एकोत्तरं शतं स्वप्ने मूर्तिमयो देवं पश्यत्येव न संशयः इदं कवचमज्ञात्वा गणेशं भजते नरः कोटिलक्षं व्रजत्वापि न मन्त्रं सिद्धितो भवेत् पुष्पाञ्जल्यट्टकं दत्त्वा मूलेनैव सकृत् पठेत् अपि वर्षसहस्राणां पूजाया फलमाप्नुयात् भूर्जे लिखित्वा स्वर्णस्तां गुटिकां धारयेद्यदि कण्ठे वा दक्षिणे भागौ स कुर्यात् वासवज्जगत् न देयं वरशिष्येभ्यो देयं शिष्येभ्य एव च अभक्ते त्वापि पुत्रेभ्यो दत्त्वा नरकमाप्नुयात् गणेशभक्तियुक्ताय साधवे च प्रयत्नतः दातव्यं तेन विघ्नेशः सुप्रसन्नो भविष्यति। इष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे हिरण्यकशिपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय स्वतपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यात् दारुणान्मुक्तः कुबेरः सम्पतं व्रजेत् पठन्तोऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशर्णं चिन्तिवरेण्यं हुं नमः पठ इमं मन्त्रं पठेत् अन्ते ततश्चि भावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिसमो ज्ञाने धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः अस्य श्रीऋणहर्तृगणपतिस्तोत्रमहामन्त्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः श्रीऋणहर्तृगणपतिर्देवता ग्लौं बीजं गः शक्तिः गं कीलकं मम सकलऋणनाशने जपे विनियोगः ॐ गणेश अङ्गुष्ठाभ्यां नमः ॐ ऋणं छिन्दितर्जनीभ्यां नमः ॐ वरेण्यं मध्यमाभ्यां नमः ॐ हुं अनामिकाभ्यां नमः ॐ नमः कनिष्ठिकाभ्यां नमः ॐ फट् करदलकरपृष्ठाभ्यां नमः ॐ गणेशहृदयाय नमः ॐ ऋणं छिन्दिरसे स्वाहा ॐ वरेण्यं शिखायै वषट् ॐ हुं कवचाय हुं ॐ नमः नेत्रत्रयाय वौषट् ॐ फट् अस्त्राय पट् ध्यानं सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मतले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्ध्यैर्युतं तं प्रणमामि देवम् ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः पट् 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 ॐ गणेशर्णं छिन्दिवरेण्यं हुं नमः पट्
ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट् ॐ गणेशरणं चिन्दिवरेण्यं हुं नमः पट्